రి ఓం శ్రీమన్నారాయణీయము అరవది ఒకటవ దశము ద్విజ పనులను అనుగ్రహించుట తృందావనతో వనస్ ఖలు గోపగోకైదం తరే భర దగ్రహం వహన్ తో నిరీక్ష किशोरलोकं क्षुधितं तृशाकुलम् अदूरतो यज्ञपरान् द्विजान् प्रतिव्यसर्जयो दिदिवियाचनायतान् गतेष्वथोतेष्वभिधाय तेऽभिधाम् कुमारकेष्वोदन याचि सुप्रभो श्रुतिस्थिरा अप्यभिनिन्युरस्रुतिं न किञ्चिदूचुश्च मही अनादरात् खिन्न धियो हि समाययुर्युक्तमिदं हि यज्वसु चिरादभक्ताः खलु ते महीसुराः कथं हि भक्तं त्वयितैः समर्प्यते निवेदयत्वं ध्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुलायिमाः इति स्मितार्द्रं भवतेरिता दारकादारजनं ययाचिरे चिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाश्चतुर्विधं भोज्य प्रगृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः विलोलपिञ्छं चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं सम समलोकयन्त ताः तदा च काचित् त्वदुपागमोद्यता गृहीतहस्तादयितेन यज्वना तदैव संचिन्त्य भवन्तमञ्जसा विवेशकैवल्यमहो आदाय भोध्या न्यनु गतिर्गृहम् पुनस्त्वदंग संगस्प्रुखयो घतीर गुरुखं। विलोक्यय నిరూప్య దోషం నిజమంగనాజనే విలోక్య భక్తి పునర్విచారి ప్రబుద్ధతీష్ ద్విజైర్మరుత్పురాధీశ నిరుంధి మే గన్ అనుగ్రహించుటాను అరవది ఒకటో దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద नारायण नारायण गोविन्द लक्ष्मी नारायण गोविन्द अरवतिरण्डव दशकमुन्द्रयागनिवारणमु कदाचित् गोपालान् विहितमखसम्भारविभवान् निरीक्ष्य त्वं शौरे मघव मदमुध्वंसितुमनाः विजानन्नप्येतान् विनयमृदु नन्दादिपशुपान् अपृच्छः को वायं जनक भवतामुद्यम इति बभाषे नन्दस्त्वां सुतननुविधेयो मघवतो मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या पशवः इति श्रुत्वा वाचं पितुरै भवानाः सरसं धिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते इदं तावत् सत्यं यदिह पशवो नः कुलधनम् तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणि क्षितितले ततस्तेप्याराध्या इति जगदि निजजनान भवद्वाचं श्रुत्वा बहुमतियुता सेपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमददुरुच्चैः क्षितिभृते प्रादक्षिण्यं सुभृशमनमन्नादरयुताः त्वमादः शैलात्मा बलिमखिलमाभीरपुरतः अवोचश्चैवं तान् किमिह वितथं मे निगदितं गिरीन्द्रोऽनन्वेष स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्ता नित्युक्ता जहृषुरखिला गोकुलजुषः परिप्रीता याताः खलु भवदुपेता व्रजजुषो व्रजं यावत् तावन् निजमखविभङ्गं निशमयन् भवन्तं जानन्नाप्यधिकरजसाक्रान्तहृदयो जा न सेहे देवेन्द्रस्त्वदुपरचितात्मोन्नतिरपि मनुष्यत्वं यातो मधुभिदपि देवेष्व विनयम् विधत्ते चेन्नष्टस्त्रिदश सदसां कोऽपि महिमा ततश्च ध्वं शिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुम् मघवा दुर्मदनिधिः त्वदावासं वासं हन्तुं प्रलय वरभुवि प्रहिण्वन् बिभ्राणः कुलिसमयमभ्रे भगमनः प्रतस्थेनैरन् प्रतस्थे, प्रतस्थे न्यैरन्तर्दहन मरुदाद्यैर्विहसितो भवन् नैव त्रिभुवनपते मोहयतिकम् सुरेन्द्रः क्रुद्धश्चेद् द्विजकरुणया शैलकृपयाप्यनाथं कोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किं नायातो गिरिभिदिति संचिन्त्य निवसन् मरुद्गेहाधीश प्रणुदमुरवैरिन् मम गदान् इन्द्रयागनिवारणमोनु अरुवदिरेण्डो दशकं समाप्तम् ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಅರವತ್ ಮೂಡವ ದಶಕ ಮು ಗೋವರ್ಧನೋದ್ಧ ದೃಶಿ ರೇಖಿಲ ತಕ್ಷಣ ಕಂಪಿತು ಲಂಗ ವ್ರದ वारिधरास्त्वया विपुलकरकमिश्रै स्तोयधाराणि पातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहि इति तेषां वचनमजितशृण्वन् मा विभीतेत्यपाणिः कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः ह सरुन्ध्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी देव देवगोवर्धनाद्रिं त्वरितमुदमुमूलो मूलतो बालदोर्भ्यां तदनुगिरिवरस्य ता प्रोद्धृतस्यास्य तावत् सिकतिलमृदु दूरतो वारितापे परिकरपरिमिश्रान् धेनुगोपानधस्तात् उपनिदध दधत्ता हस्तपद्मेन शैलम् उपनिदध दध धत्ता हस्तपद्मेन शैलं भवति विधृतशैले बालिकाभिर्वयस्यैः अपि केलिलापादिलोले सविधमिलित कण्डूयति सति पशुपालास्तोषमैषन्त सर्वे अतिमहान् वामके करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलं द्विति त्वदवलोकिभिराकथि गोपकैः अहहधार्ष्ण्यममुष्य यधितबाहुरसाववरोपयेत् इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तकमुग्रमवर्षयत् अचलति त्वयि देवपदात् पदम् सर्वजले च घनोत्करे अपहृते मरुतामरुताम् पति समुपाद्रवत् सममुपेयुषि वर्षभरे तदा पशुपधेऽनुकुले च विनिर्गते भुवि विभो भूधरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव कः श्रमः ಿ ದಸೈ ಕಮಲಾ ಗುರುಪುರ ಮಾಂಗದರ್ಧನೋದ್ಧ ಸಪ್ತಮ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಅರವದ ನಾಲ್ಗ ದಶಕ ಗೋವಿಂದಾಭಿಷೇಕು परमपददर्शनम् आलोक्यशैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे, त्वाम विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गाय ताते तव प्रभावः पूर्वाधिकस्त्वय्यनुराग एषा मैधिष्ठतावद् बहुमानभारः ततोऽवमानोदिततत्त्वबोधः सुराधिराजः सः दिव्य गव्या उपेत्यतुष्टावस स्पृष्ट्वा पदाब्जं स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यषिञ्चत् ऐरावतोपाहृत दिव्यगङ्गापाथोऽभिरिन्द्रोऽपि च जात हर्षः गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते जगत्रयेसे त्वयि गोकुलेसे तथाभिषिक्ते सति गोपवाटः न केऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमगाः पुरीं त्वं तां वारुणीं कारणमर्त्यरूपः ससंभ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्य तातम् उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकन बद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तद् दुरापमन्यैस्त्वमदीदृशस्तान् स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्नः खलु गोपसङ्घास्त्वयैव भूमन् पुनरुद्धृतास्ते

ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಅರವತಿ ಐದವ ದಶಕ ರಾಸಕ್ರೀಡಕೈ ಗೋಪಿಕ ತರಲಿ ವಚ್ಚುಟ ಸಾಧಯುತುಂ ಪ್ರವೃತ್ತಃ सान्द्रेण चान्द्रमहसा शिशिरीकृतासे प्रापूरयो मुरलिकां यमुना वनान्ते सम्मूर्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्छयन्तमखिलं भुवनान्तराळं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेहकृत्य निरतास्तनयः प्रसक्ताः कान्तोपसेवनपराश्च सरोरुहाक्ष्यः सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः काश्चिन्निजाङ्गपरिभूषणमादधानाः वेणुप्रणादमुपकर्ण्य मागता ननु तथैव विभूषिताभ्यः ता एव संरुचिरे तव लोचनाय हारं नितम्बभुवि काचन धारयन्ती काञ्चीं च कण्ठभुवि देव समागता त्वां हारित्वमात्मजघनस्य मुकुन्दतुभ्यं व्यक्तं ब इव मुग्धमुखी विशेषात् काचित्कुचे पुनरसज्जित व्यामोहतः परवधूभिरलक्ष्यमाणा व्या त्वामाययौ निरुपमप्रणयाति भारराज्याभिषेकविधये कलसीधरे वा काश्चिद्गृहात् किल निरेतुमपारयन्त्यः त्वामेव देवहृदये सुदृढं विभाव्य देहं विधूय परचित् सुखरूपमेकं त्वामाविशन् परमिमाननु ननु धन्या धन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यो नार्यो परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं चित् चित्ते वहन्नमृतमश्रममश्नुवीय अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मितार्द्रवदनः करुणावलोकी निःसीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृद्य हर मे पवने सरोगान् ್ರೀಡಕೈ ಗೋಪಿಕ ತರಲಿ ವಚ್ಚು ಟಾನು ಅರವದ ಐದು ದಶಕ ಸಮಾಪ್ತಮ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓ